तैलपूर्ण प्रज्वालितो ज्ञानमय प्रदीपः ॐ प्रपन्न पारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतहे नमः जगद्गुरुम्। श्रीकृष्णाय परमात्मने नमः। श्रीमद्भगवद्गीता अथ प्रथमोऽध्यायः। अर्जुन विषादयोगः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय। सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसङ्गम्य राजा वचनमब्रवीत् पश्यैता पाण्डुपुत्राणाम् आचार्यमहतिं च मुं व्यूढां द्रुपदपुत्रेण समायुधि युयुधानो विराटश्च द्रुपदश्च महारथः धृष्टकेतुश्चेकितानः काशीराजस्य वीर्यवान् पुरुचित् कुन्तिभोजश्च शैलश्च नरपुङ्गवः उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः। अधियज्ञात्मकं स्तोत्रा देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथमुपेयोषि नियतात्मभिः। श्रीभगवानुवाच अक्षरं ब्रह्म परमं समावोऽध्यात्ममुच्यते भूतभावोद्भवकरः अधियज्ञोऽहमेवात्र देहे देहभृताम्बरा अन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरम् प्रयाति समद्भावं याति नास्मस्य संशयः। यं वापि स्मरन् भावं त्यजन्ते कलेवरं तं नमेवैति कौन्तेय सदा तद्भावभावितः। तस्मात् सर्वेषु कालेषु मामनुस्मरयुज्य च मय्यर्पितमनो बुद्धिः मामेवैष्यस्य संशयः। अभ्यासयोगयुक्तेन चेतसा नान्यगामिना अनोरणीयां समनुस्मरेत्यः सर्वस्य दातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात्। प्रयाणकाले मनसाचलेन भक्तायुक्तो योगफलेन चैव भ्रुवोर्मध्ये प्राणमवेक्ष्य सम्यक् सतं परं पुरुषमुपैति दिव्यम्। यदक्षरं वेदविदो वदन्ति विशन्ति यद्यतयो वीतरागाः यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण प्रवक्ष्ये। सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च मूर्ध्याध्यायात्मना प्राणम् आस्थितो योगधारणे प्रयाति त्यजन्तेहं स याति परमां गतिम्। अनन्यचेतसा सततं यो मां स्मरति दिव्यशः तस्याहं सुलभं पादानित्ययुक्तस्य योगिनः। मामुपेत्य पुनर्जन्म दुःखालयमशाश्वतं प्राप्नुवन्ति महात्मानः संसिद्धिं परमां गताः। ब्रह्मभुवनलोकाः पुनरावर्तिनोऽर्जुन मामुपेतु कौन्तेय पुनर्जन्म न विद्यते। सहस्रयुगपर्यन्तम् करवामहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। ॐ शोमा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतङ्गमय। ॐ शान्ति शान्ति शान्तिः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते।
నృసింహాయని నమోస్తుతే. జై శ్రీమన్నారాయణ.